नवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काश्यपेयं महाद्भुतं तं मेरुं सर्वपापज्ञं प्रणतोऽस्मि दिवाकरं तदिशङ्खतुषारम्भं क्षीरोधार्णवसम्भवं नमामि शिशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुलिकाश्यामं रूपेण प्रतिमं सौम्यं सौम्यगुणापेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्धमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत्तु शुभसन्महितं दिवावादित्यवारात्रौ विघ्नशान्तिर्भविष्यति।